वीरः हनूमान् महिरावणसंहारम्। हनूमान् शरवेगेन ततः निर्गत्य यत्र चन्द्रसेना स्थापिता तं प्रकोष्ठम् अन्विष्यन् गतवान्। सः अविलम्बेन अन्तःपुरं प्राप्तवान्। तच्च भवनं चन्द्रशिलाभिः निर्मितम् आसीत्। विविधैः शिल्पैः तत् अलङ्कृतम् आसीत् अपि। भवनभित्तिषु तत्र तत्र मणिमाणिक्यादयः योजिताः आसन्। अतः तद्भवनं घोरे अन्धकारे अपि सम्यक् प्रकाशते स्म। भवनद्वारे रक्षकत्वेन कोऽपि राक्षसः न आसीत्। सर्वे कालीमन्दिरे प्रचलतः उत्सवस्य निमित्तं गताः आसन्। किन्तु भवनद्वारे कश्चन घोरः राक्षससर्पः रक्तवर्णाभ्यां नेत्राभ्याम् इतस्ततः पश्यन् रक्षणकार्यं करोति स्म। यदा हनूमान् तं राक्षससर्पं दृष्टवान् तदा एव तेन सर्पेण अपि हनूमान् दृष्टः। सः सर्पः झटिति फूत्कुर्वन् पुच्छम् उन्नीय अग्रे आगच्छत्। मानवस्य इव तस्यापि पादौ आस्ताम्। तस्य मुखात् अग्निज्वाला धूमः च निर्गच्छति स्म। सः हनूमतः गिलनार्थम् अग्रे आगच्छत्। तावता भवनस्य कस्माच्चित् प्रकोष्ठात् स्त्रीकण्ठतः निर्गतः आर्तस्वरः श्रुतः। अनन्तरक्षणे एव हनूमान् सूक्ष्मरूपं प्राप्य राक्षससर्पस्य मुखं प्रविष्टवान्। उदरभागं प्राप्य शरीरं वर्धयन् सर्पस्य उदरं भित्त्वा बहिः आगतवान् च। सर्पः प्राणैः वियुक्तः सन् अपतत्। हनूमान् भवनस्य अन्तः गतवान्। समग्रे भवने अन्धकारः आसीत्, किन्तु यत्र यत्र मणयः माणिक्यादयः च आसन् तत्र अल्पा कान्तिः दृश्यते स्म। स्त्रियः आर्तनादः यस्याः दिक्तः श्रुतः तां दिशाम् अनुसृतवान् हनूमान्। तावता पुनरपि स एव आर्तनादः श्रुतः। कशाताडनशब्दः अपि श्रुतः। हनूमान् वेगेन धावन् तं प्रकोष्ठं प्राप्तवान् यत्र चन्द्रसेना बद्धा आसीत्। प्रकोष्ठस्य द्वारम् अन्तर्भागतः कीलितम् आसीत्। अतः हनूमान् उपरिस्थितात् वातायनतः दृष्टिम् अन्तः प्रसारितवान्। प्रकोष्ठे कषायहस्ता तर्जनतरा कण्टकिनी दैन्येन पश्यन्ती चन्द्रसेना च दृष्टे। आये मायाविनि, भवती कं कालीमन्दिरं प्रति प्रेषितवती? सत्यं वदतु, अन्यथा भवतीं परशुना छित्त्वा भवत्याः रक्तं पास्यामि। वञ्चिकां मायाविनीं भवतीम् एतं पाताललोकम् आनयतः महिरावणस्य बुद्धिः सर्वथा मलिना एव। तदस्तु, भवती तत्र कं प्रेषितवती? वदतु तावत्। आये वदतु रे इति वदन्ती वृद्धा कण्टकिनी चन्द्रसेनां कण्ठे गृहीत्वा मारयितुं प्रयत्नं कृतवती। हनूमान् झटिति स्वपुच्छं दीर्घीकृत्य प्रकोष्ठस्य अन्तः प्रेषितवान्। चन्द्रसेनां कण्ठे गृहीत्वा मारयितुं प्रयत्नं कुर्वतीं कण्टकिनीं स्वपुच्छेन कण्ठे गृहीतवान्। झटिति आकृष्टवान् च। तदा कण्टकिन्याः ग्रहणात् चन्द्रसेना मुक्ताऽभवत्। ततः हनूमान् पुच्छेन ग्रहणं दृढीकुर्वन् कण्टकिनीं गतप्राणां कृतवान्। प्राणैः विरहितं कण्टकिन्याः शरीरम् अधः अपतत्। हनूमान् अनन्तरम् एकेन एव मुष्टिप्रहारेण प्रकोष्ठस्य द्वारं भित्त्वा अन्तः गतवान्। भीत्या कम्पमानां चन्द्रसेनां विनयेन नमस्कृत्य स्वपरिचयम् उक्त्वा आगमनकारणं प्रवृत्तं समग्रं च संक्षेपेण निवेदितवान्। रामनामश्रवणतः एव चन्द्रसेनायाः दुःखं पूर्णतः अपगतम्। सा आनन्देन उक्तवती, आञ्जनेय, यत् प्रवृत्तं तत् सौभाग्याय एव अभवत्।
रामदर्शनार्थम् अवकाशः प्राप्तः मया। महिरावणस्य प्राणरहस्यम् अहम् अवश्यं वदामि, किन्तु भवता प्रत्युपकाररूपेण वचनं दातव्यं यत् महिरावणस्य संहारस्य अनन्तरं भवतीम् अहम् अवश्यं रामसमीपं नेष्यामि इति। एतत् सन्तोषेण अङ्गीकृतवान् हनूमान्। अनन्तरं चन्द्रसेना तत् स्थलं हनूमन्तं सूचितवती यत्र महिरावणस्य प्राणाः निगूहिताः आसन्। एतत् श्रुत्वा हनूमान् झटिति ततः बहिः आगत्य आकाशमार्गम् आश्रित्य सप्तसमुद्रान् अतिक्रम्य ज्वालामुखपद्मसमीपं गतवान्। उग्राः ज्वालाः एव तस्य पद्मस्य दलानि आसन्। हनूमान् अग्निदेवं स्मरन् तत् पद्मं प्रविष्टवान्। ततः नालमार्गेण मकरबिलं प्रविष्टवान् च। मकरबिले भूत्कुर्वन्तः घोराः सर्पाः आसन्। पिशाचाः अपि हूंकुर्वन्तः आसन्। हनूमान् उच्चैः गर्जनं कुर्वन् मुष्टिप्रहारादिभिः तान् इतस्ततः अपसार्य अग्रे गतवान्। तावता समग्रां गुहाम् आक्रम्य स्थितः कश्चन कराळः घोरः राक्षसाकारः तस्य पुरतः आगतः। श्वेतश्मश्रुणा रक्तनेत्राभ्यां च युक्तः आसीत् स च आकारः। तस्य घोराकारस्य विकटाट्टहासेन सा गुहा व्याप्ता आसीत्। अये अपसरतु, कः भवान् इति कठोरस्वरेण पृष्टवान् हनूमान्। तदा सः घोराकारः पुनरपि हसित्वा अवदत्, अहं वेतालः अस्मि। भूतप्रेतपिशाचानां नायकः अस्मि। भवान् कः? अत्र द्वावेव आगन्तुम् अर्हतः। एकः महिरावणः, अपरः शक्तिशाली कश्चित्। भवान् महिरावणः तु न। एवं तर्हि सः अपरः शक्तिशाली भवान् एव स्यात् इति। तदा हनूमान् उच्चैः हसित्वा अवदत्, आये वेताल, धिक् भवन्तम्। स्वेच्छया श्मशाने येन भवता विहरणीयम् आसीत् सोऽयम् इदानीम् एवं बन्दी इव गुहायां निवसति खलु। आहो दुर्दर्शा भवतः, अन्यथा मम बाहुः भवन्तं मर्दयिष्यति इति। पश्याम तावत् भवतः बाहुबलम्। यत् इच्छति तत् करोतु भवान् इति उपहासपूर्वकम् अवदत् वेतालः। तदा हनूमान् दृढया मुष्ट्या वेतालं बलात् प्रहृतवान्। वेतालः भूमौ अपतत्। अनन्तरक्षणे उत्थाय हनूमन्तं नमस्कृत्य, आर्य आञ्जनेयवर्य, अहं धन्योऽस्मि। अल्पस्य अकार्यस्य कारणतः अहं शापवशात् एतस्यां गुहायां बन्दी आसम्। हनूमतः स्पर्शात् भवतः शापविमुक्तिः इति उक्तवान् आसीत् शिवः। अद्य अहं शापात् मुक्तः, जयतु हनूमान् इति उक्त्वा ततः अदृश्यः अभवत्। हनूमान् गुहायाम् अग्रे गतवान्। तत्र उन्नतायां वेदिकायां गोलाकारिका रत्नपेटिका आसीत्। ताम् आवृत्य उग्राः ज्वालाः ज्वलन्ति स्म। यदा हनूमान् पेटिकायाः समीपं गतवान् तदा ताः ज्वालाः हनूमन्तम् अपि आक्रान्तवत्यः। हनूमान् झटिति प्रलयमारुतसदृशेन निश्वासेन ताः ज्वालाः निवारयितुं प्रयत्नं कृतवान्, किन्तु ज्वालाः न शान्ताः, प्रत्युत क्षणे क्षणे अवर्धन्त। हनूमान् हस्तौ उन्नीय अग्निदेवं नमस्कुर्वन्, हे अग्निदेव, अहं भवतः मित्रस्य वायोः पुत्रः अस्मि, मयि कृपां प्रदर्शयतु इति प्रार्थितवान्। अनन्तरक्षणे एव ज्वालाः शान्ताः। तावता पेटिकायाः उपरि स्थितायाः कान्तितः वचनानि निर्गतानि, अये आञ्जनेय,
एकं प्रधानम् अंशं वक्तुम् एव अहम् एवं घोररूपं धृत्वा आगतवान् आसम्। पेटिकायां स्थिताः पञ्चभ्रमराः भवता युगपत् मारणीयाः। तदर्थं भवता पञ्चमुखत्वं प्राप्तव्यम्। मुखमारुतेन तान् भ्रमरान् युगपत् मुखे नीत्वा चर्वणपूर्वकं मारणीयाः ते। स्मरतु एतत् इति। हनुमान् अग्निदेवं नमस्कृतवान्। अनन्तरं भ्रमरयुक्तां रत्नपेटिकाम् उन्नीय वायुवेगेन रामलक्ष्मणयोः समीपं गतवान् च। रामलक्ष्मणौ तु असङ्ख्यान् महिरावणान् निरन्तरं मारयन्तौ आस्ताम्। हनुमान् उच्चैः सिंहनादं कुर्वन् महिरावणस्य पुरतः अवतीर्य रत्नपेटिकां प्रदर्शयन् तम् उक्तवान्, अये पाताललङ्केश्वर, भवतः प्राणाः यत्र निक्षिप्ताः तां पेटिकाम् अहम् आनीतवान् अस्मि। प्राणरक्षणार्थम् एषः अन्तिमः अवकाशः। रामलक्ष्मणौ यदि भवान् क्षमां प्रार्थयेत् तर्हि सजीवं तिष्ठेत् इति। स्वस्य पञ्चप्राणैः युक्तां रत्नपेटिकां दृष्टवतः महिरावणस्य मुखं विच्छायं जातम्। वज्रायुधेन आहतः इव सः महत् दुःखम् अनुभूतवान्। एतेन एव दुःखेन सः उक्तवान्, अये वानर, तस्यां पेटिकायां मम प्राणाः स्युः नाम, किन्तु पेटिका उद्घाटिता चेत् भवतः रामलक्ष्मणयोः चापि प्राणाः अपि निर्गमिष्यन्ति इति तु स्मरतु। यदा पेटिका उद्घाट्यते तदा भ्रमराः ततः बहिः आगत्य भवन्तं रामलक्ष्मणौ च दृष्ट्वा भवतां शरीरे कालकूटविषं पूरयन्ति। तेन विषेण भवन्तः दग्धाः भविष्यन्ति। अतः भवता न केवलं मम प्राणाः आनीताः, अपि तु स्वस्य रामलक्ष्मणयोः च मरणकारणम् अपि आनीतम्। अतः यदि प्राणाः प्रियाः स्युः तर्हि पेटिकाम् अधः स्थापयतु इति। मरणात् कथमपि आत्मानं रक्षितुं मयि भीतिं जनयितुम् इच्छति वा भवान्? भोः स्मरतु, भवतः वचनात् न कापि भीतिः मम इति उक्तवान् हनुमान्। अविवेकेन पेटिका उद्घाटिता चेत् भवतः रामलक्ष्मणयोः च मरणम् अवश्यं भविष्यति। तेन रावणस्य मम च प्रियम् एव भवता कृतं भवति इति पुनः उक्तवान् महिरावणः। एतत् श्रुत्वा हनुमान् उच्चैः हसन् उक्तवान्, आत्मरक्षणोपायं वयं जानीमः एव। वञ्चनया रामलक्ष्मणौ अत्र भवान् यत् आनीतवान् तस्य फलरूपेण मरणम् अवश्यं प्राप्तव्यं भवता। मरणात् पूर्वम् अन्यत् किमपि तन्त्रं प्रदर्शनीयम् अस्ति चेत् तदपि प्रदर्शयतु इति। हनूमतः निर्भयतां दृष्ट्वा क्रुद्धः महिरावणः उच्चस्वरेण, आये कण्टकिनी कण्टकिनी, चन्द्रसेनाम् एतत्क्षणे एव मारयतु इति आज्ञापितवान्। तदा हनूमान् मन्दहासपूर्वकम् उक्तवान्, अये मायाविन्, भवतः बुद्धेः अपेक्षया कण्टकिन्याः बुद्धिः तीक्ष्णा। सा किञ्चित् कालात् पूर्वम् एव चन्द्रसेनां मारयितुम् उद्युक्ता आसीत्, किन्तु दौर्भाग्यवशात् स्वयम् एव प्राणैः वियुक्ता अभवत् इति। किं प्रवर्तते इति न ज्ञातवान् महिरावणः। सः उच्चैः चीत्कारं कुर्वन् उन्मत्तः इव व्यवहरन् समीपे यत् लब्धं तेन रामलक्ष्मणौ उद्दिश्य क्षिप्तवान्। आत्मनः शरीरे स्वयं व्रणम् उत्पाद्य रक्तबिन्दून् भूमौ पातितवान् अपि। ततः शतशः महिरावणाः जन्म प्राप्य रामलक्ष्मणौ आक्रान्तवन्तः। एतत् सर्वं दृष्ट्वा हनूमान् शिवं ध्यायन् पञ्चमुखानि प्राप्तवान्।
पञ्चभिः अपि मुखैः हनूमान् उच्चैः हुङ्कृतवान्। यदा सः रत्नपेटिकायाः आवरणम् अपनीतवान् तदा घोरः शब्दः श्रुतः। महिरावणस्य प्राणभूताः ते पञ्चभ्रमराः प्रलयकालीनं झेङ्कारं कुर्वन्तः पेटिकातः निर्गत्य हनूमन्तं दंष्टुम् अग्रे आगतवन्तः। हनूमान् पञ्चभिः अपि मुखैः युगपत् उच्छ्वसन् वायुं भ्रमरान् चापि अन्तः स्वीकृतवान्। एवं भ्रमरेषु एकैकः हनूमतः एकैकस्मिन् मुखे युगपत् अपतत्। हनूमान् निर्दयं चर्वणेन तान् भ्रमरान् युगपत् मारितवान्। मृतानां तेषां शरीरभागं भूमौ पातितवान् च। अनन्तरक्षणे एव सर्वे मायामहिरावणाः भूमौ पतिताः मृताः अभवन् अपि। एवं मायामहिरावणाः समग्रा सेना च नष्टा चेदपि महिरावणः रणरङ्गात् न प्रतिनिवृत्तः। सः रामलक्ष्मणौ उद्दिश्य विविधान् बाणान् प्रयुक्तवान्। तदा रामः एकं दिव्यास्त्रं प्रयुज्य महिरावणस्य शिरः कर्तितवान्। महिरावणस्य शरीरं भूमौ अपतत्। एवं महिरावणस्य संहारः जातः। पञ्चमुखः हनूमतः रामलक्ष्मणयोः च उपरि पुष्पवृष्टिः जाता। ब्रह्मादिदेवाः शिवः च अत्र प्रत्यक्षाः अभवन्। ब्रह्मा रामम् उक्तवान्, एषः महिरावणः कालनेमेः अंशात् उत्पन्नः आसीत्। हनूमतः साहाय्येन भवान् तं मारितवान्। हनूमान् शिवस्य अंशात् उत्पन्नः अस्ति। अतः महिरावणस्य संहारार्थम् आवश्यकां सप्तसमुद्रेभ्यः अनन्तरं स्थितां रत्नपेटिकाम् आनेतुं समर्थः अभवत् इति। शिवः हनूमन्तम् आशीर्वादेन अनुगृह्णन् उक्तवान्, आञ्जनेय, भवतः शक्तिसाहसादयः अपूर्वाः। असाध्यम् अपि कार्यं साधितवान् अस्ति भवान्। अन्यथा महिरावणस्य संहारः एव न अभविष्यत्। इतः परं यः पञ्चमुखस्य भवतः स्वरूपं स्मरिष्यति सः भूतप्रेत पिशाचादिपीडितः मुक्तः भविष्यति इति। अनन्तरं हनूमान् पञ्चमुखस्वरूपम् उपसंहृत्य ब्रह्माणं परमेश्वरं च नमस्कृतवान्। रामलक्ष्मणयोः सदा जयः भवतु इति आशीर्वादेन अनुगृह्य ब्रह्मशिवादयः देवाः ततः अन्तर्हिताः अभवन्। गमनतः पूर्वं ब्रह्मा रामम् आदिष्टवान् यत् पाताललङ्काराज्यस्य राजा मत्स्यवल्लभः भवतु इति। एतदनुगुणं रामः मत्स्यवल्लभम् आहूय सिंहासने उपवेशितवान्। चन्द्रसेनायै यत् वचनं दत्तं तत् स्मरन् हनूमान् श्रीरामं विनयेन निवेदितवान्, प्रभो, यदि चन्द्रसेनायाः साहाय्यं न अभविष्यत् तर्हि महिरावणस्य प्राणाः कुत्र स्युः इति ज्ञातुम् अहं सर्वथा न अशक्ष्यम्। महिरावणस्य संहारस्य अनन्तरं प्रभुं रामचन्द्रं भवत्याः समीपम् अवश्यम् आनेष्यामि इति चन्द्रसेनायै पूर्वम् एव वचनं दत्तवान् आसम्। अतः चन्द्रसेनायाः समीपं भवता गन्तव्यम् इति सविनयं निवेद्यते मया इति। एतत् श्रुत्वा अङ्गीकारपूर्वकं शिरः चालयन् श्रीरामः उक्तवान्, अस्तु तर्हि गच्छाम तावत् इति। एतत् श्रुत्वा हनूमान् नितरां सन्तुष्टः। सः मार्गं प्रदर्शयन् चन्द्रसेनायाः प्रकोष्ठदिशि गतवान्। श्रीरामः मन्दहासपूर्वकं हनूमन्तम् अनुसृतवान् अनुवर्तते।